मुदाकरात्तमोदगं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिदेवदैत्यकं नदाशुभासुनाशकं नमामि तं विनायकम् न ते तरातिभीकरं नवोतिदार्कभास्वरं नमः सुरारिनिर्झरं नतातिकापदुत्तरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं तरेतरोधरं वरं वरेव भक्त्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं सिरन्तनोक्तिभाजनं पुरारिपूर्वनन्तनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्च याति भूषणं कपोलदानवारणं भजे पुराणवारणम् निदान्तकान्तदन्तकान्तिमन्दकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्दनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेण योन्वगं प्रजल्पति प्रभातके हृदीश्वरन् गणेश्वरम् अरोगदामदोषतां सुसाहिती सुपुत्रतां समाहितायुरष्टभूतिः मभ्युपैति सोचिरात्।